संस्कृतस्य गंगा प्रवहति देवोऽपि संस्कृतं कथयति त्रिंशः सर्गः श्रीरामकर्तृकं विश्वामित्रयज्ञस्य संरक्षणं राक्षसानां संहरणं च अथ तौ देशकालज्ञौ राजपुत्रावरिन्दमौ देशे काले च वाक्यज्ञौ अब्रूतां कौशिकं वचः भगवन् श्रोतुमिच्छामो यस्मिन् काले निशाचरौ संरक्षणीयौ तौ ब्रूहि नातिवर्तेत तत्क्षणम् एवं ब्रुवाणौ काकुत्स्थौ त्वरमाणौ युयुत्सया सर्वे ते मुनयः प्रीताः प्रशशंसुर्नपात्मजौ अद्य प्रभृति षड्रात्रं रक्षतां राघवौ युवां दीक्षांगतो येष मुनिः मौनित्वं च गमिष्यति तौ तु तद्वचनं श्रुत्वा राजपुत्रौ यशस्विनौ अनिद्रं षडहोरात्रं तपोवनमरक्षताम् उपासाञ्चक्रतुर्वीरौ यत्तौ परमधन्विनौ ररक्षतुर्मुनिवरं विश्वामित्रमरिन्दमौ अथ काले गते तस्मिन् षष्ठे हनि तदा गते सौमित्रिमब्रवीद् रामो यत्तो भवसमाहितः रामस्यैवं ब्रुवाणस्य त्वरितस्य युयुत्सया प्रज्ज्वाल ततो वेदिः सोपाध्याय पुरोहिता सदर्भचमसश्रुक्का ससमित्कुसुमोच्चया विश्वामित्रेण सहिता वेदिर्जज्ज्वालसर्त्विजा मन्त्रवच्च यथा न्यायं यज्ञोऽसौ संप्रवर्तते आकाशे च महान् शब्दः प्रादुरासीत् भयानकः आवार्य गगनं मेघो यथा प्रावृषि दृश्यते तथा मायां विकुर्वाणौ राक्षसा बभ्यधावताम् मारीचश्च सुबाहुश्च तयोरनुचरास्तथा आगम्य भीमसङ्काशा रुधिरौघानवासृजन् तां तेन रुधिरौघेण वेदीं वीक्ष्य समुक्षितां सहसाभिद्रुतो रामः तानपश्यत्ततो दिवि तावापतन्तौ सहसा दृष्ट्वा राजीवलोचनः लक्ष्मणं त्वभिसंप्रेक्ष्य रामो वचनमब्रवीत् पश्य लक्ष्मण दुर्वृत्तान् राक्षसान् पिशिताशनान् मानवास्त्रसमाधूतान् अनिलेन यथा घनान् करिष्यामि न संदेहो नोत्सहे हन्तुमीदृशान् इत्युक्त्वा वचनं रामः चापे संधाय वेगवान् मानवं परमोदारं अस्त्रं परमभास्वरं चिक्षेप परमक्रुद्धो मारीचोरसि राघवः सतेन परमास्त्रेण मानवेन समाहतः संपूर्णं योजनशतं क्षिप्तः सागर संप्लवे विचेतनं विघूर्णन्तं
शीतेषु बलपीडितं निरस्तं दृश्यमारीचं रामो लक्ष्मणमब्रवीत्। पश्य लक्ष्मण शीतेषु मानवं मनुसंहितं मोहयित्वा नयत्येनं न च प्राणैर्वियुज्यते इमानपि वधिष्यामि निर्घृणान् दुष्टचारिणः राक्षसान् पापकर्मस्थान् यज्ञघ्नान् रुधिराशनान्। इत्युक्त्वा लक्ष्मणं चाशु लाघवं दर्शयन्निव विगृह्य सुमहच्चास्त्रम् आग्नेयं रघुनन्दनः। सुबाहूरसि चिक्षेप सविद्धः प्राप तद्भुवि शेषान् वायव्यमादाय निजघान महायशाः। राघव परमोदारो मुनीनां मुदमावहन् सहत्वा राक्षसान् सर्वान् यज्ञघ्नान् रघुनन्दनः। ऋषिभिः पूजितस्तत्र यथेन्द्रो विजये पुरा। अथ यज्ञे समाप्ते तु विश्वामित्रो महामुनिः निरीतिका दिशो दृष्ट्वा काकुत्स्थमिदमब्रवीत्। कृतार्थोऽस्मि महाबाहो कृतं गुरुवचस्त्वया सिद्धाश्रममिदं सत्यं कृतं वीर महायशः। स हि रामं प्रशस्यैवं ताभ्यां सन्ध्यामुपागमत। इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे त्रिंशः सर्गः। नमः संस्कृताय।